क्षरं ब्रह्म व्याहरन्ति त्रयस्तिखाः तस्मै तारात्मने मेधा दक्षिणामूर्तये नमः न त्वायं मुनयस्सर्वे परं यान्ति दुरासदं नकाररूपिणे मेधा दक्षिणामूर्तये नमः मोहजालविनुर्मुक्तो ब्रह्मविद्याति यत्पदं मोकाररूपिणे मेधा दक्षिणामूर्तये नमः भवमाश्रित्यय विद्वा नभवोह्य भवत्परा भकाररूपिणे मेधा दक्षिणामूर्तये नमः गगानकारवद्भ्रान्ता मनुभात्यखिलं जगत् गकाररूपिणे मेधा दक्षिणामूर्तये नमः वटमूलनिवासो यो लोकानां प्रभुरव्ययः वकाररूपिणे मेधा दक्षिणामूर्तये नमः तेजोभिर्यस्य सूर्यो सौकालक्लृप्तिकरो भवेत् ते काररूपिणे मेधा दक्षिणामूर्तये नमः गच्छति पुरसंहारे यत्कालविषभञ्जने दकाररूपिणे मेधा दक्षिणामूर्तये नमः क्षिप्रभवति वाक्तिधिर्यन्ना मस्मरणां नृणाम् छिकाररूपिणे मेधा दक्षिणामूर्तये नमः नाकारव्याचो यः सुप्तं सन्दीपयति मे मना नाकाररूपिणे मेधा दक्षिणामूर्तये नमः मूर्तये ह्यष्टधायस्य जगज्जन्मादिकारणं मूकाररूपिणे मेधा दक्षिणामूर्तये नमः तत्त्वं ब्रह्मास्ति परममिति यद्गुरुबोधितः तरे पतात्मने मे मेधा दक्षिणामूर्तये नमः ेयं विदित्वा ब्रह्मध्यारुषयो यान्ति निर्वृतिं ऐकाररूपिणे मेधा दक्षिणामूर्तये नमः महतां देवमित्याहुर्णि गमागमयोऽस्ति वा मकाररूपिणे मेधा दक्षिणामूर्तये नमः सर्वस्य जगतो ह्यन्तबहिर्योव्याप्य संस्थितः त्याकाररूपिणे मेधा दक्षिणामूर्तये नमः त्वमेव जगतः साक्षी सृष्टिस्थित्यन्तकारणम् मेकाररूपिणे मेधा दक्षिणामूर्तये नमः धामेति दातृसृष्टेर्यत्कारणं कार्यमुच्यते धाम्काररूपिणे मेधा दक्षिणामूर्तये नमः प्रकृतेर्यत्परं ध्यात्वा तादात्मं याति वै मुनिः मेधा मेधा दक्षिणामूर्तये नमः ज्ञानिनोऽयमुपास्यन्ति तत्त्वातीतं चिदात्मकं ज्ञाकाररूपिणे मेधा दक्षिणामूर्तये नमः प्रज्ञा सञ्जायते यस्य ध्याननामार्भिनादिभिः प्रकाररूपिणे मेधा दक्षिणामूर्तये नमः यस्य स्मरणमात्रेण नरोमुक्तः सम्बन्धनात् चकाररूपिणे मेधा दक्षिणामूर्तये नमः छवेर्यन्नेन्द्रियाण्या उर्विषये स्विहजाड्यतां चकाररूपिणे मेधा दक्षिणामूर्तये नमः स्वान्ते विदां जाडानां यो दूरे तिष्ठति चिन्मयः स्वाकाररूपिणे मेधा दक्षिणामूर्तये नमः हारप्राय फणीन्द्राय सर्वविद्याप्रदायिने हाकाररूपिणे मेधा दक्षिणामूर्तये नमः इति स्त्रीमेधा दक्षिणामूर्तिमन्त्रवर्णपदस्तुति त्वं पूर्णः मूलमन्त्रम् ॐ नमो भगवते दक्षिणामूर्तये मह्यमेधां प्रज्ञा प्रयच्छस्त्वाः ॐमित्येकाक्षरं ब्रह्म व्याहरन्ति त्रयस्तिखाः तस्मै तारात्मने मेधा दक्षिणामूर्तये नमः नत्वायं मुनयस्तर्वे परं यान्ति दुरासदं नकाररूपिणे मेधा दक्षिणामूर्तये नमः मोहजालविनुर्मुक्तो ब्रह्मविद्याति यत्पदं मोकाररूपिणे मेधा दक्षिणामूर्तये नमः भवमाश्रित्यय विद्वा नभवोह्य भवत्परा भकाररूपिणे मेधा दक्षिणामूर्तये नमः गगानकारवद्भ्रान्ता मनुभात्यखिलं जगत् गकाररूपिणे मेधा दक्षिणामूर्तये नमः वटमूलनिवासो यो लोकानां प्रभुरव्ययः वकाररूपिणे मेधा दक्षिणामूर्तये नमः तेजोभिर्यस्य सूर्यो चौकालक्लृप्तिकरो भवेत् ते काररूपिणे मेधा दक्षिणामूर्तये नमः गच्छति पुरसंहारे यःकालविषभञ्जने दकाररूपिणे मेधा दक्षिणामूर्तये नमः क्षिप्रभवति वाक्सिद्धिर्यन्ना मस्मरणान् नृणां शिकाररूपिणे मेधा दक्षिणामूर्तये नमः नाकारव्याचो यः सुप्तं सन्दीपयति मे मना नाकाररूपिणे मेधा दक्षिणामूर्तये नमः मूर्तये ह्यष्टधायस्थ जगज्जन्मादिकारणं मूकाररूपिणे मेधा दक्षिणामूर्तये नमः तत्त्वं ब्रह्मासि परममिति यद्गुरुबोधितः तरे पदात्मने मे मेधा दक्षिणामूर्तये नमः येयं विदित्वा ब्रह्मद्यारुषयो यान्ति निर्वृतिं एकाररूपिणे मेधा दक्षिणामूर्तये नमः महतां देवमित्याहुर्नि गमागमयोऽस्ति वा मकाररूपिणे मेधा दक्षिणामूर्तये नमः सर्वस्य जगतो ह्यन्तबहिव्याप्य संस्थितः ्याकाररूपिणे मेधा दक्षिणामूर्तये नमः त्वमेव जगतः साक्षी तृष्टिस्तित्यन्तकारणं मेकाररूपिणे मेधा दक्षिणामूर्तये नमः धामेति दातृसृष्ट्यैर्यत्कारणं कार्यमुच्यते धां काररूपिणे मेधा दक्षिणामूर्तये नमः प्रकृतेर्यत्परं ध्यात्वा तादात्मं याति वै मुनिः विकाररूपिणे मेधा दक्षिणामूर्तये नमः ज्ञानिनोऽयमुपास्यन्ति तत्त्वातीतं चिदात्मकं ज्ञाकाररूपिणे मेधा दक्षिणामूर्तये नमः प्रज्ञा सञ्जायते यस्य ध्याननामार्भिनादिभिः प्रकाररूपिणे मेधा दक्षिणमूर्तये नमः यस्य स्मरणमात्रेण नरोमुक्तसम्बन्धनात् यकाररूपिणे मेधा दक्षिणमूर्तये नमः छवेर्यन्नेन्द्रियाण्या उर्विषये स्विहजाड्यतां छकाररूपिणे मेधा दक्षिणामूर्तये नमः स्वान्ते विदाम् जाडानां यो दूरे तिष्ठति चिन्मयः स्वाकाररूपिणे मेधा दक्षिणामूर्तये नमः हारप्राय फणीन्द्राय सर्वविद्याप्रदायिने आकाररूपिणे मेधा दक्षिणामूर्तये नमः इति स्त्रीमेधा दक्षिणामूर्ति दक्षिणामूर्तिमन्त्रवर्णपदस्तुति म्पूर्णः मूलमन्त्रम् ॐ नमो भगवते दक्षिणामूर्तये मह्यमेधां प्रज्ञा प्रयच्छस्वा ओम् इत्येकाक्षरं ब्रह्म व्याहरन्ति त्रयस्तिखाः तस्मै तारात्मने मेधा दक्षिणामूर्तये नमः न त्वायं मुनयस्तर्वे परं यान्ति दुरासदं नकाररूपिणे मेधा दक्षिणामूर्तये नमः मोहजालविनुर्मुक्तो ब्रह्मविद्याति यत्पदं मोकाररूपिणे मेधा दक्षिणामूर्तये नमः भवमाश्रित्यय विद्वा नभवोह्य भवत्परा भकाररूपिणे मेधा दक्षिणामूर्तये नमः गगानकारवद्भ्रान्ता मनुभात्यखिलं जगत् गकाररूपिणे मेधा दक्षिणामूर्तये नमः वटमूलनिवासो यो लोकानां प्रभुरव्ययः वकाररूपिणे मेधा दक्षिणामूर्तये नमः तेजोभिर्यस्य सूर्यो सौकालक्लृप्तिकरो भवेत् ते मेधा दक्षिणामूर्तये नमः दक्षति पुरसंहारे यःकालविषभञ्जने तकाररूपिणे मेधा दक्षिणामूर्तये नमः क्षिप्रभवति वाक्सिद्धिर्यन्ना मस्मरणान् नृणाम् शिकाररूपिणे मेधा दक्षिणामूर्तये नमः नाकारव्याचो यः सुप्तं सन्दीपयति मे मना नाकाररूपिणे मेधा दक्षिणामूर्तये नमः मूर्तये ह्यष्टधायस्य जगज्जन्मादिकारणं मूकाररूपिणे मेधा दक्षिणामूर्तये नमः तत्त्वं ब्रह्मास्ति परममिति यद्गुरुबोधितः सरेपतात्मने मे मेधा दक्षिणामूर्तये नमः येयं विदित्वा ब्रह्मद्यारुषयो यान्ति निर्वृतिं ेकाररूपिणे मेधा दक्षिणामूर्तये नमः महतां देवमित्याहुर्णिगमागमयोऽस्ति वा मकाररूपिणे मेधा दक्षिणामूर्तये नमः सर्वस्य जगतो ह्यन्तबहिर्योव्याप्य संस्थितः क्याकाररूपिणे मेधा दक्षिणामूर्तये नमः त्वमेव जगतः साक्षी तृष्टिस्तित्यन्तकारणम् मेकाररूपिणे मेधा दक्षिणामूर्तये नमः धामेति दातृसृष्टेर्यत्कारणं कार्यमुच्यते धाम्काररूपिणे मेधा दक्षिणामूर्तये नमः प्रकृतेर्यत् परं ध्यात्वा तादात्मं याति वै मुनिः मेधा मेधा दक्षिणामूर्तये नमः ज्ञानिनोऽयमुपास्यन्ति तत्त्वातीतं चिदात्मकं ज्ञाकाररूपिणे मेधा दक्षिणामूर्तये नमः प्रज्ञा सञ्जायते यस्य ध्याननामार्भिनादिभिः प्रकाररूपिणे मेधा दक्षिणामूर्तये नमः यस्य स्मरणमात्रेण नरो मुक्तः यकाररूपिणे मेधा दक्षिणामूर्तये नमः छवेर्यन्नेन्द्रियाण्या उर्विषये स्विहजाड्यतां चकाररूपिणे मेधा दक्षिणामूर्तये नमः स्वान्ते विदां जाडानां यो दूरे तिष्ठति चिन्मयः स्वाकाररूपिणे मेधा दक्षिणामूर्तये नमः हारप्राय फणीन्द्राय सर्वविद्याप्रदायिने हाकाररूपिणे मेधा दक्षिणामूर्तये नमः इति स्त्रीमेधा दक्षिणामूर्तिमन्त्रवन्नपदस्तुति त्वं पूर्णः मूलमन्त्रम् ॐ नमो भगवते दक्षिणामूर्तये मह्यमेधां प्रज्ञा प्रयच्छस्त्वा